दीपस्त्वमेव जगतां दयिता रुचिस्ते दीर्घं तमः प्रतिनिवृत्य मितं युवाभ्यां स्तव्यं स्तव प्रियमतः शरणोक्तिवश्यं स्तोतुं भवन्त मकलश्यति जन्तुरेशः दीपपापोहरो नृणं दीप आपन्निवारकः दीपो विधत्ते सुकृतिं दीपः सम्पत्प्रदायकः देवानां तुष्टितो दीपः पितॄणां प्रीतिदायकः देवानां तुष्टितो दीपः पितॄणां प्रीतिदायकः दीपं ज्योतिपरं ब्रह्म दीपं ज्योतिः जनार्दनः दीपो हरतु मे पापं सन्ध्यादीपं नमोऽस्तु ते। या स्त्री पतिव्रता लोके गृहे दीपं तु पूरयेत् दीपप्रदक्षिणं कुर्यात् सा भवेद्वै सुमङ्गला इति दीपलक्ष्मीस्तोत्रं सम्पूर्णम्।